देवीनारायणीयं दशकं 23 महालक्ष्मी अवतारः। रम्भस्य पुत्रो महिषासुरप्राक् तीव्रैस्तपोभिर्द्रुहिणात् प्रसन्नात् अवध्यतां पुंभिरवाप्यदृष्टो न मे मृतिः च व्यचिन्तेत्। सचक्षुराद्यैरसुरैः समेतः शक्रादिदेवान् युधि पद्मजं च रुद्रं च विष्णुं च विजित्य नाके वसन् बलाद्यज्ञहविर्जहार। चिरं वृषं दैत्यनिपीडितास्ते देवा समं पद्मज शङ्कराभ्यां हरिं समेत्यासुरदौष्ट्यमूचुः त्वां संस्मरन् देवि मुरारिराः। सुरा वयं तेन रणेति घोरे पराजिता दैत्यवरो बलिष्ठः मत्तो वृषं पुंभिरवध्यभावान् ननस्त्रियो युद्धविचक्षणाश्च। तेजोभिरेका भवति हनश्चेत् सैवासुरान् भीमबलान् निहन्ता यथा भवत्येतदरं तथैव सम्प्रार्थयामोऽवतु नो महेशी। एवं हरौ वक्तरि पद्मजातात् तेजो भवद्राजसरक्तवर्णं शिवादभूताम् असरौप्यवर्णं नीलप्रभं सात्विकमच्युताच्च। तेजांस्य भुवन् विविधानि शक्रं मुखामरेभ्यो मिषतोऽखिलस्य संयोगतस्तान्यचिरेण मातः स्त्रीरूपमष्टादशहस्तमापुः। तत्तु त्वमासि शुभदे महालक्ष्म्याख्या जगन्मोहनमोहनाङ्गी। त्वं ह्येव भक्ता भयदानदक्षा भक्तद्रुहा भीतिकरी च देवी। सत्यस्त्वमुच्चैश्चकृषिट्टहासं सुरा प्रहृष्टा वसुधा च कम्पे चुक्षोभसिन्धुर्गिरयो विचेलोर्दैत्यश्च मत्तो महिषश्चुकोप। त्वां सुन्दरीं चारमुखात् स दैत्यो विज्ञाय कामी विससर्ज दूतं सच्चेश्वरीं दैत्यगुणान् प्रवक्ता त्वां नेतु कामो विफलोद्यमोऽभूत्। प्रलोभनैस्त्वाम् अथ देवशक्तिं ज्ञात्वापि वाक्यैरनुनेतु कामः एकैकश प्रेषयत् स्म दूतान् त्वां कामिनीं कर्तुम् इमे न शेकुः। अवेहि मां पुच्च विषाणहीनं पारं वहन्तं महिषं द्विपादं हिंसन्ति मां स्वर्ति जनास्त्वमेव रक्षाकरी मे शुभदे नमस्ते। श्रीमात्रे नमः।